ओम श्री गणेशाय नमः। अथ प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः, सारो यमीश्वरपदाम्बुरुहस्य सेवा। ये नार्चयन्ति गिरिशं समये प्रदोषे, ये नार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढाः, ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवनेत्री जगन्नित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमये नु भजन्ति सर्वे। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरवप्राप्सरसां गणाश्च। ये त्रिलोकनिलया सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिनेज्यमाने, सर्वे प्रसीदन्ति सुधाधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयो निन्ये न दानाद्यै सुकर्मभिः। आदो दारिद्र्यमापन्नः, पुत्रस्थे द्विजभामिनि। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः, सारो यमीश्वरपदाम्बुरुहस्य सेवा। ये नार्चयन्ति गिरिशं समये प्रदोषे, ये नार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढाः, ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र,
सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने
सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवनेत्री जगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये
एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाण देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाण देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य
विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्
सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवनेत्री जगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके
कैलासशैलभुवनेत्रिजगन्नित्रीं गौरीं निवेश्य कनका चितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवनेत्रिजगन्नित्रीं गौरीं निवेश्य कनका चितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः
एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैषु कर्मभिः आदौ दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैषु कर्मभिः आदौ दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्
ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद् हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगन्नित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवप्राप्सरसां गणाश्च ये त्रिलोकनिलया
सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थस्थाः। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाढ्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुधाधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्य सुकर्मभिः। आदो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्।